विष्णुर्वस्त्रेमान् भव ब्रह्मायुराजुर्भव आयुराजुर्भव इमे त्रिजे पद्महस्ते सुगन्धे वक्षस्थले पुण्यसृजायमाने प्रमोदमानैरभिमन्यमाने पुत्रैः पौत्रैः श्रीवर्धतां दीर्घमायुः गृहे मुनजा मुनजा गृहे गृहे मुनजः मुनजा वसन्ति वसन्ति मुनजा मुनजा वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवानां कवचः कवचो देवानां देवानां कवचः कवचः पार्थिवासः पार्थिवासः कवचः कवचः पार्थिवासः पार्थिवास इति पार्थिवासः देवा इदमिदं देवा देवा इदं मे इदं मे सुमनस्य मानौ मे सुमनस्य माना वेति सुमनस्य मानौ दिवि देवा देवा दिवि दिवि देवाः देवा वसवो वसवो देवा देवा वसवः वसवो दीर्घं दीर्घं वसवो वसवो दीर्घं दीर्घमायुराजुर्दीर्घं दीर्घमायुः पश्यति पुत्रं पश्यति पौत्रं प्रप्रजरा पशुभिर्मिथुनैर्जायते यस्तेवं विदुषाग्निहोत्रं जग्वते य उतेन देवं वेद शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते दीर्घमायुरस्तु अखंड आयुः आरोग्य सिद्धिरस्तु उद्योगानन्तरं कल्याणमस्तु।